ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराणं चतुर्थस्कन्धो अथ द्वाविंशोऽध्यायः। महाराज पृथुंकु सनकादिंकर उपदेश। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुका। मैत्रेय उवाच जनेषु प्रगृढेष्वेवं पृथुं पृथुलविक्रमं तत्रोपजग्मुर्मुनयो चत्वारः सूर्यवर्चसः तांस्तु सिद्धेश्वरान् राजा ब्रह्मणो अवतरोर्चिषा लोकान् पापान् कुर्वत्या सानुगोचष्टलक्षितान् तद्दर्शनोद्गतान् प्राणान् प्रत्यादित सुरीभूतितः ससदस्यानुगो वैन्य इन्द्रियेषु गुणानिव गौरवाज्जन्त्रितः सभ्यः प्रश्रयानतकन्धर विधिवत् पूजयाञ्चक्रे गृहीत्याध्यरोहणासनान् तत्पादशौचसलिलैर्मार्जितालकबन्धनः तत्र शीलवतामृतम् आचरानुमानयन्मिन्निव हाटकासन आसीनं स्वधिष्णेष्वैव पावकान् श्रद्धा संयम संयुक्तः प्रीतः प्राह भवाग्रजा। पृथुरुवाच अहो आचरितं किं मे मङ्गलं मङ्गलायन यस्य वो दर्शनं ह्यासीत् दुर्दर्शानां च योगिभिः किं तस्य दुर्लभतरम् इह लोके परत्र च यस्य विप्राः प्रसीदन्ति शिवो विष्णुश्च सानुवः नैव लक्ष्यते लोकान् पर्यटतोऽपि जान् यथा सर्वदृशं सर्वम् आत्मानं ज्येष्ठहेतवः अधुना अपि ते धन्यः साधवो गृहमेधिनः यद्गृहाय वर्जात्मु तृणुम्भु विवास्वरवराः व्याळाळयद्रुमा वैतेऽप्यरिक्ताखिलसम्पद यद्गृहा तीर्थपादीय पादवितीर्थविवर्जिता
स्वागतं वो द्विजश्रेष्ठा तद्व्रतानि मुमुक्षुव चरन्ति श्रद्धया धीरा बाला एव बृहन्ति च कच्चिन्नः कुशलं नाथ इन्द्रियार्थार्थभेदिनां व्यसना व्यापयेतस्मिन् पतितानां स्वकर्मभिः भवत्सु कुशलप्रश्न आत्मा रामे सुनेष्यते कुशला कुशला यत्र न सन्ति मतिवृत्तयः तदहं कृतविश्रम्भ सुहृदो वस्तवस्मिनां सम्पृच्छे भवेतस्मिन् क्षेमः केनान्यथा भवेत् व्यक्तमात्मवतामात्मा भगवानात्मभावन स्वानामानुग्रहाय मां सिद्धरूपी चरत्यजः मैत्रेय उवाच पृथोस्तत्र सूक्तमाकर्ण्य सारं सुष्ठुं मितं मधु स्मयमान इव प्रीत्या कुमारः प्रत्युवाचः सनत्कुमार उवाच साधु पृष्टं महाराज सर्वभूतहितात्मना भवता विदुषा चापि साधूनां मतिरीदृशी संगमः खलु साधूनां उभयेषां तसम्मतः यत्सम्भाषणसम्प्रश्नः सर्वेषां वितनोति सन् अस्त्येव राजन् भवतो मधुद्विषः पादारविन्दस्य गुणानुवादने रतिर्दुरापा विजुनोति नष्टिकी कामं कषायं मलमन्तरात्मनः शास्त्रे स्वीयानेव सुनिश्चितो नृणां क्षमस्व सद्यक् ब्रीम्बिमृषेषु हेतु असंग आत्म व्यतिरिक्त आत्मनि दृढारतिर्ब्रह्मणि निर्गुणे च जा सा श्रद्धया भगवद्धर्मचर्यया जिज्ञासयाध्यात्मिकयोगनिष्ठया योगेश्वरोपासनया च नित्यं पुण्यश्रवः कथया पुण्यया च अर्थेन्द्रिया राम सुगोष्ठतृष्णया तत्सम्मता नाम परिग्रहेण च विविक्तरुच्या परितोष आत्मन् विना हरेर्गुणपीयूषपानात् अहिंसया पारमहंसचर्यया श्रुत्या मुकुन्दा चरितग्रसीधुना जमैरकामैर्नियमैश्चापैर्निन्द्यया निरीहया द्वन्द्वतितिक्षया च हरेर्मुहुस्तत्परकर्णपूर गुणाभिधानेन विजृम्भमाणया भक्त्या ह्यसङ्गः सदसत्यनात्मनि सन्निर्गुणे ब्रह्मणि चान्दसारतिः यदा रतिर्ब्रह्मणि नैष्टिक्य पुमान् आचार्यवान् ज्ञानविरागरं हसा दहत्यवीर्यं हृदयं जीवकोशं पञ्चात्मकं योनिमिवोत्थितोऽग्निः दग्धाशयो मुक्तसमस्ततद्गुणो नैवात्मनो बहिरन्तर्विचष्टे परात्मनोर्जद्व्यवधानं पुरस्तात् स्वप्ने तथा पुरुषस्तद्विनाशे आत्मानम् इन्द्रियार्थं च परं जदुभयोरपि सत्याशय उपाधौ वै पुमान् पश्यति नान्यदा निमित्ते सति सर्वत्र जडतावपि पुरुषः आत्मनश्च परस्यापि भिदां पश्यति नान्यता इन्द्रियैर्विषयाकृष्टैराक्षिप्तं ध्यायतां मनः चेतनां हरते बुद्धेः स्तम्भस्तोयोमिव हृदात् भ्रश्यत्यनुस्मृतिश्चिन्तं ज्ञानभ्रंशः श्रुतिक्षये तद्रोधं कवयः प्राहुर् आत्मापन्नः भवात्मनः नातः परतरो लोक पुंसः स्वार्थ व्यतिक्रमः यत् अध्यन्यस्य प्रेयस्य आत्मन्यः स्वव्यतिक्रमात् अर्थेन्द्रियार्थाभिध्यानं सर्वार्थापन्नभो नृणां भ्रंसितो ज्ञानविज्ञानात् जेना विशति मुख्यतां न कुर्यात् कर्हिचित् सङ्गं तमस्तीव्रं तितिरिषुः धर्मार्थ काममोक्षाणां यदत्यन्तविघातकम् तत्रापि मोक्ष एवार्थ आत्यन्तिकतयस्यते त्रैवर्ग्योऽर्थो जतो नित्यं कृतान्तभयसंयुतः
परे अपरे च व्यभावा गुणव्यतिकरादनु न तेषां विद्यते क्षमम् अशीष विध्वंसितास्माम् तत्त्वं नरेन्द्र जगतामसतत्सुतासं देहेन्द्रियासुधीषणात्मभिरावृतानां यः क्षेत्रवित्तपतया हृदि विश्वगाभि प्रत्यक्षकास्ति भगवान् तमोतम् एवेहि स्वस्मि यस्मिन्निदं सदसदात्मतया विभाति माया विवेकविधुतिः सजीवायि बुद्धि तं नित्यमुक्तपरिशुद्ध विबुद्धतस्त्वं प्रत्यूढकर्म कलिलप्रकृतिं प्रपद्ये यत्पादपङ्कजपलाशविलासभक्त्या कर्माशयं ग्रथितमुद्ग्रथयन्ति सन्तः तद्वन्नरिक्तमतयो जतयोऽपि रुद्ध स्रोतो गणास्तमरणं भज वासुदेवम् कृच्छ्रो महानिह भवार्णवप्लवेषां षड्वर्गनक्रमसुखेन व्यतितरिसन्ति तत्त्वं हरेर्भगवतो भजनीयमङ्घ्रि क्लूर्तोडूपं व्यसनमुत्तरदुस्तरार्णम् मैत्रेयोवाच स एवं ब्रह्मपुत्रेण कुमारेण त्वमेधसा दर्शितात्मगतिः सम्यक् प्रशस्त्योवाच तं नृपः राजोवाच कृतो मेऽनुग्रहः पूर्वं हरिणार्तानुकम्पिना तम् आपादयितुं ब्रह्मन् भगवन् द्वयमागतः निष्पादितश्च कार्त्स्येन भगवत् अभिघृणालुभिः साधुच्छिष्टं हि मे सर्वम् आत्मना सह किं ददे प्राणादारः सुता ब्रह्मन् गृहाश्च सपरिच्छदा राज्यं बलं वहीकोश इति सर्वं निवेदितं सैनापत्यं च राज्यं च दण्डनेतृत्वमेव च सर्वलोकाधिपत्यं च वेदशास्त्रविदर्हति स्वमेव ब्राह्मणो भुङ्क्ते स्वयं वस्ते स्वं ददाति च तस्योवानुग्रहेणान्नं भुञ्जन्ते क्षत्रियादयः जैरीदृशी भगवतो गतिरात्मवादे एकान्ततो निगमिभिः प्रतिपादितानः तुष्यन्तं त्वभक्तकरुणः स्वकृतेन नित्यं को नाम तत्प्रतिकरोति विनोदपात्रम् मैत्रेयोवाच तमात्मयोगपतय आदिराजेन पूजिता शीलं तदीयं संसन्तः हे भुवनि स्मतां नृणां वैनस्तु धुर्यमहतां संस्थित्याध्यात्मशिक्षया आप्तकामं विवात्मानम् इमेन आत्मन्यवस्थितः कर्माणि च तथा कालं तथा देशं तथा बलं यथोचितं तथा वित्तम् अकरोत् ब्रह्मसात्कृतम् फलं ब्रह्मणि विन्यस्य निर्विसङ्गः समाहितः कर्माध्यक्षं च मन्वान आत्मानं प्रकृतेः परं गृहेषु वर्तमानोऽपि ससाम्राज्यस्यान्वितः नासज्जतेन्द्रियार्थेषु निरहं मतिरर्कवात् एवं अध्यात्मयोगेन कर्माण्यनुसमाचरन् पुत्रानुत्पादयामास पञ्चार्चिस्यातमसम्मतान् विजिताश्वं धूम्रकेशं हर्यक्षं द्रविणं वृकं सर्वेषां लोकपालानां दधारैकः पृथुर्गुणान् गोपीथाय जगत्सृष्टे काले स्वे स्वे च्युतात्मकः मनोवाग्वृत्तिभिः सौम्यैर्गुणैः संरञ्जयन् प्रजाः राजत्यधानामाधेयं सोमराज इवापर सूर्यवत् विसृजन् गृह्णन् प्रतपंश्च भुवो वसु दुर्धर्ष तेजसेवाग्निर्महेन्द्र इव दुर्जयः तितिक्षया धरित्रीव द्यौरुवाभीष्टदो नृणां वर्षति स्म यथा कामं पर्जन्य इव तर्पयन् समुद्र इव दुर्बोध सत्त्वेनाचलराडिव धर्मराडिव शिक्षायामाश्चर्ये हिमवानिव कुबेर इव कोशोढ्य
गुप्तार्थो वरुणो यथा मातरिष्वेव सर्वात्मा बलेन सहसौजसा अविसह्यतया देवो भगवान् भूतराडिव कंदर्प एव सौन्दर्ये मनस्वी मृगराडिव वात्सल्ये मनुवर्तॄणां प्रभुत्वे भगवानज बृहस्पतिर्ब्रह्मवादे आत्मवत्त्वे स्वयं हरि भक्त्या गोगुरुविप्रेषु विश्वक्सेनानुवर्तिषु क्रिया प्रश्रयशीलाभ्याम् आत्मतुल्यः परोद्यमे कीर्त्योर्ध्वगीतया पुंभिस्त्रैलोक्य तत्र तत्र प्रविष्टः कर्णरन्ध्रेषु स्त्रीणां रामः सतामिव। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुचरिते 22 भीमस्यापि रणे भङ्गो मुने अपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।